अथ श्रीपरमेश्वरस्तुतिस्तोत्रम्। त्वमेकः शुद्धोऽसि त्वयि निगमबाह्यामलमयं प्रपञ्चं पश्यन्ति भ्रमपरवशाः पापनिरताः। बहिस्तेभ्यः कृत्वा स्वपदशरणं मानय विभो। गजेन्द्रे दृष्टं ते शरणद वदान्यं स्वपददम्। न सृष्टेऽस्ते हानिर्यदि कृपयातोऽवसि च मां। त्वयानेके गुप्ता व्यसनमिति ते अस्ति श्रुतिपथे। अतो मामुद्धरतुं घटय मयि दृष्टासु विमलां। न रिक्तां मे याञ्चां स्वजनव्रतकर्तुं भवहरे। कदाहं भो स्वामिन्नियत मनसा त्वां हृदि भजन् भद्रे संसारे यन्वरत दुःखे अतिविरसः। लभेयं तां शान्तिं परं मुनिभिर्याह्यधिगता। दयां कृत्वा मे त्वं वितरपरशान्तिं भवहर। विधाता चेद्विश्वं सृजति सृजतां मे शुभकृतिं। विदुश्चेत्पातामावतु जनिमृतेर्दुःखजलधे। हरः संहर्ता संहरतु मम शोकं सजनकं। यथाहं मुक्तः स्यां किमपि तु तथा ते विदधताम्। अहं ब्रह्मानन्दस्त्वमपि च तदाख्यः सुविदितस्ततोऽहं भिन्नो नो कथमपि भवतः श्रुतिदृशा। तथा चेदानीं त्वं त्वयि मम विभेदस्य जननीं स्वमायां संवार्य प्रभव मम भेदं निरसितुं। कदाहं हे स्वामिन्ज निमृतिमयं दुःखनिबिडं भवं हित्वा सत्ये अनवरतसुखे स्वात्मवपुषि। रमे तस्मिन् नित्यं निखिलमुनयो ब्रह्मरसिका। रमन्ते यस्मिंस्ते कृत सकलकृत्या यतिवरा। पठन्त्येके शास्त्रं निगमपरे तत्परतया। यजन्त्यन्ये त्वां वै ददति च पदार्थास्तव हितान्। अहं तु स्वामिस्ते शरणं गमं संसृतिभयाद्यथा। ते प्रीतिः स्याद्धितकर तथा त्वं कुरु विभो। अहं ज्योतिर्नित्यो गगनमिव तृप्तः सुखमयः। श्रुतौ सिद्धो द्वैतः कथमपि न भिन्नोऽस्मि विद्युतः। इति ज्ञाते तत्त्वे भवति च परः संसृतिलया। ततस्तत्त्वज्ञानं मयि सुघटयेस्त्वं हि कृपया। अनादौ संसारे जनिमृति मये दुःखितमना। मुमुक्षुः सङ्कश्चिद् भजति हि गुरुं ज्ञानपरमम्। ततो ज्ञात्वायं वै तुदति न पुनः क्लेशनिवहै। भजेऽहं तमदेवं भवति च परो यस्य भजनात्। विवेको वैराग्यो न च शमदमाद्याः षड्परे। मुमुक्षा मे नास्ति प्रभवति कथं ज्ञानममलम्। अतः संसाराब्धेस्तरन् सरणिं मामुपदिशन्। स्वबुद्धिं श्रोतीं मे वितर भगवन् सत्त्वं हि कृपया। कदाहं भो स्वामिन् निगममतिवेद्यं शिवमयं चिदानन्दं नित्यं श्रुतिहृतपरिच्छेदनिवहम्। त्वमर्थाभिन्नं त्वाम्भिरम् इहात्मन्यविरतं। मनीषामेवं मे सफलय वदान्य स्वकृपया। यदर्थं सर्वं वै प्रियं सुधनादिप्रभवति। स्वयं नान्यार्थो ह्रिप्रिय इति च वेदे प्रविदितम्। स आत्मा सर्वेषां जनिमृतिमतां वेदगदितस्ततोऽहं तं वेद्यं सततममलं यामि शरणम्। मया त्यक्तं सर्वं कथमपि भवेत् स्वात्मनि मतिस्त्वदीया। माया मां प्रति तु विपरीतं कृतवती। ततो अहं किं कुर्यां न हि मम मतिः क्वापि चरति। दयां कृत्वा नाथ स्वपदशरणं देहि शिवदाम्। नगा दैत्याः कीशा भवजलधिपारं हि गमितास्त्वया। चान्ये स्वामिन् किमिति समये अस्मिच्छयितवान्। न हेलां त्वं कुर्यास्त्वयि निहित सर्वे मयि विभो। न हि त्वाहं हित्वा
कमपि शरणं चान्यमगमम्। अनन्ताद्या विज्ञानगुणजलधेस्ते अनन्तं गमनतः। न पारं यायात्तव गुणगणानां कथमयम्। गुणवद्धि त्वामजनिमृतिहरं याति परमां गतिं योगी प्राप्यामिति मनसि बुद्ध्वाहमन्वहम्। इति श्रीपरमेश्वरस्तुतिस्तोत्रं सम्पूर्णम्। अथ श्रीपरमेश्वरस्तुतिस्तोत्रम्। त्वमेकः शुद्धोऽसि त्वयि निगमबाह्यामलमयं प्रपञ्चं पश्यन्ति भ्रमपरवशाः पापनिरताः। बहिस्तेभ्यः कृत्वा स्वपदशरणम् आनय विभो। गजेन्द्रे दृष्टं ते शरणद वदान्यं स्वपददम्। न सृष्टेऽस्ते हानिर्यदि कृपयातोऽवसि च मां। त्वयानेके गुप्ता व्यसनमिति ते अस्ति श्रुतिपथे। अतो मामुद्धरतुं घटय मयि दृष्टा सुविमलां। न रिक्तां मे याञ्चां स्वजनव्रतकर्तुं भवहरे। कदाहं भो स्वामिन्नियत मनसा त्वां हृदि भजन् भद्रे संसारे यन्वरत दुःखे अतिविरसः। लभेयं तां शान्तिं परं मुनिभिर्याह्यधिगता। दयां कृत्वा मे त्वं वितरपरशान्तिं भवहर। विधाता चेद्विश्वं सृजति सृजतां मे शुभकृतिं। विधुश्चेत्पातामावतु जनिमृतेर्दुःखजलधे। हरः संहर्ता संहरतु मम शोकं सजनकं। यथाहं मुक्तः स्यां किमपि तु तथा ते विदधताम्। अहं ब्रह्मानन्दस्त्वमपि च तदाख्यः सुविदितस्ततोऽहं भिन्नो नो कथमपि भवतः श्रुतिदृशा। तथा चेदानीं त्वं त्वयि मम विभेदस्य जननीं स्वमायां संवार्य प्रभव मम भेदं निरसितुं। कदाहं हे स्वामिञ्ज निमृतिमयं दुःखनिबिडं भवं हित्वा सत्ये अनवरतसुखे स्वात्मवपुषि। रमे तस्मिन् नित्यं निखिलमुनयो ब्रह्मरसिका। रमन्ते यस्मिंस्ते कृत सकलकृत्या यतिवरा। पठन्त्येके शास्त्रं निगमपरे तत्परतया। यजन्त्यन्ये त्वां वै ददति च पदार्थास्तव हितान्। अहं तु स्वामिस्ते शरणं गमं संसृतिभयाद्यथा। ते प्रीतिः स्याद्धितकर तथा त्वं कुरु विभो। अहं ज्योतिर्नित्यो गगनमिव तृप्तः सुखमयः। श्रुतौ सिद्धोऽद्वैतः कथमपि न भिन्नोऽस्मि विद्युतः। इति ज्ञाते तत्त्वे भवति च परः संसृतिलया। ततस्तत्त्वज्ञानं मयि सुघटयेस्त्वं हि कृपया। अनादौ संसारे जनिमृति मये दुःखितमना। मुमुक्षुः संकश्चिद्भजति हि गुरुं ज्ञानपरमम्। ततो ज्ञात्वायं वै तुदति न पुनः क्लेशनिवहै। भजेऽहं तमदेवं भवति च परो यस्य भजनात्। विवेको वैराग्यो न च शमदमाद्याः षड्परे। मुमुक्षा मे नास्ति प्रभवति कथं ज्ञानममलम्। अतः संसाराब्धेस्तरन् सरणिं मामुपदिशन्। स्वबुद्धिं श्रोतीं मे वितर भगवन् सत्त्वं हि कृपया। कदाहं भो स्वामिन् निगममतिवेद्यं शिवमयं चिदानन्दं नित्यं श्रुतिहृतपरिच्छेदनिवहम्। त्वमर्थाभिन्नं त्वाम्भिरम् इहात्मन्यविरतं। मनीषामेवं मे सफलय वदान्य स्वकृपया। यदर्थं सर्वं वै प्रियं सुधनादिप्रभवति। स्वयं नान्यार्थो ह्रिप्रिय इति च वेदे प्रविदितम्। स आत्मा सर्वेषां जनिमृतिमतां वेदगदित। तस्ततोऽहं तं वेद्यं सततममलं यामि शरणम्। मया त्यक्तं सर्वं कथमपि भवेत् स्वात्मनि मतिस्त्वदीया।
माया मां प्रति तु विपरीतं कृतवती। ततो अहं किं कुर्यां न हि मम मतिः क्वापि चरति। दयां कृत्वा नाथ स्वपदशरणं देहि शिवदां। नगा दैत्याः कीशा भवजलधिपारं हि गमितास्त्वया। चान्ये स्वामिन् किमिति समये अस्मिच्छयितवान्। न हेलां त्वं कुर्यास्त्वयि निहित सर्वे मयि विभो। न हि त्वाहं हित्वा कमपि शरणं चान्यमगमम्। अनन्ताद्या विज्ञान गुणजलधेस्ते अनन्तं गमनतः। न पारं यायात्तव गुणगणानां कथमयम्। गुणवद्धि त्वामजनिमृतिहरं याति परमां गतिं योगी प्राप्यामिति मनसि बुद्ध्वाहमन्वहम्। इति श्री परमेश्वरस्तुतिस्तोत्रं सम्पूर्णम्। अथ श्री परमेश्वरस्तुतिस्तोत्रम्। त्वमेकः शुद्धोऽसि त्वयि निगमबाह्यामलमयं प्रपञ्चं पश्यन्ति भ्रमपरवशाः पापनिरताः। बहिस्तेभ्यः कृत्वा स्वपदशरणं आनय विभो। गजेन्द्रे दृष्टं ते शरणद वदान्यं स्वपददम्। न सृष्टेऽस्ते हानिर्यदि कृपयातोऽवसि च मां। त्वयानेके गुप्ता व्यसन्नमिति ते अस्ति श्रुतिपथे। अतो मामुद्धरतुं घटय मयि दृष्टा सुविमलां। न रिक्तां मे याञ्चां स्वजनरतकर्तुं भवहरे। कदाहं भो स्वामिन्नियत मनसा त्वां हृदि भजन् भद्रे संसारे यन्वरत दुःखे अतिविरसः। लभेयं तां शान्तिं परं मुनिभिर्याह्यधिगता। दयां कृत्वा मे त्वं वितरपरशान्तिं भवहर। विधाता चेद्विश्वं सृजति सृजतां मे शुभकृतिं। विधुश्चेत्पातामावतु जनिमृतेर्दुःखजलधे। हरः संहर्ता संहरतु मम शोकं सजनकं। यथाहं मुक्तः स्यां किमपि तु तथा ते विदधताम्। अहं ब्रह्मानन्दस्त्वमपि च तदाख्यः सुविदितस्ततोऽहं भिन्नो नो कथमपि भवतः श्रुतिदृशा। तथा चेदानीं त्वं त्वयि मम विभेदस्य जननीं स्वमायां संवार्य प्रभव मम भेदं निरसितुं। कदाहं हे स्वामिञ्ज निमृतिमयं दुःखनिबिडं भवं हित्वा सत्ये अनवरतसुखे स्वात्मवपुषि। रमे तस्मिन् नित्यं निखिलमुनयो ब्रह्मरसिका। रमन्ते यस्मिंस्ते कृत सकलकृत्या यतिवरा। पठन्त्येके शास्त्रं निगमपरे तत्परतया। यजन्त्यन्ये त्वां वै ददति च पदार्थास्तव हितान्। अहं तु स्वामिस्ते शरणं गमं संसृतिभयाद्यथा। ते प्रीतिः स्याद्धितकर तथा त्वं कुरु विभो। अहं ज्योतिर्नित्यो गगनमिव तृप्तः सुखमयः। श्रुतौ सिद्धो द्वैतः कथमपि न भिन्नोऽस्मि विद्युतः। इति ज्ञाते तत्त्वे भवति च परः संसृतिलया। ततस्तत्त्वज्ञानं मयि सुघटयेस्त्वं हि कृपया। अनादौ संसारे जनिमृति मये दुःखितमना। मुमुक्षुः संकश्चिद् भजति हि गुरुं ज्ञानपरमम्। ततो ज्ञात्वा यं वै तुदति न पुनः क्लेशनिवहै। भजेऽहं तमदेवं भवति च परो यस्य भजनात्। विवेको वैराग्यो न च शमदमाद्याः षड्परे। मुमुक्षा मे नास्ति प्रभवति कथं ज्ञानममलम्। अतः संसाराब्धेस्तरन् सरणिं मामुपदिशन्। स्वबुद्धिं श्रोतीं मे वितर भगवन् सत्त्वं हि कृपया। कदाहं भो स्वामिन् निगममतिवेद्यं शिवमयं चिदानन्दं नित्यं श्रुतिहृतपरिच्छेदनिवहम्। त्वमर्थाभिन्नं त्वाम्भिरम् इहात्मन्यविरतं
मनीषामेवं मे सफलय वदान्य स्वकृपया। यदर्थं सर्वं वै प्रियं सुधनादिप्रभवति स्वयं नान्यार्थो ह्रिप्रिय इति च वेदे प्रविदितम्। स आत्मा सर्वेषां जनिमृतिमतां वेदगदित् तस्ततोऽहं तं वेद्यं सततममलं यामि शरणम्। मया त्यक्तं सर्वं कथमपि भवेत् स्वात्मनि मतिस्त्वदीया माया मां प्रति तु विपरीतं कृतवती। ततो अहं किं कुर्यां न हि मम मतिः क्वापि चरति दयां कृत्वा नाथ स्वपदशरणं देहि शिवदाम्। नगा दैत्याः कीशा भवजलधिपारं हि गमितास्त्वया चान्ये स्वामिन् किमिति समये अस्मिच्छयितवान्। न हेलां त्वं कुर्यास्त्वयि निहित सर्वे मयि विभो न हि त्वाहं हित्वा कमपि शरणं चान्यमगमम्। अनन्ताद्या विज्ञान गुणजलधेस्ते अनन्तं गमनतः न पारं यायात्तव गुणगणानां कथमयम्। गुणवद्धि त्वां जनिमृतिहरं याति परमां गतिं योगी प्राप्यामिति मनसि बुद्ध्वाहमन्वहम्। इति श्रीपरमेश्वरस्तुतिस्तोत्रं सम्पूर्णम्। अथ श्रीपरमेश्वरस्तुतिस्तोत्रम्। त्वमेकः शुद्धोऽसि त्वयि निगमबाह्यामलमयं प्रपञ्चं पश्यन्ति भ्रमपरवशाः पापनिरताः। बहिस्तेभ्यः कृत्वा स्वपदशरणं आनय विभो गजेन्द्रे दृष्टं ते शरणद वदान्यं स्वपददम्। न सृष्टेऽस्ते हानिर्यदि कृपयातोऽवसि च मां त्वयानेके गुप्ता व्यसन्नमिति ते अस्ति श्रुतिपथे। अतो मामुद्धरतुं घटय मयि दृष्टा सुविमलां न रिक्तां मे याञ्चां स्वजनव्रतकर्तुं भवहरे। कदाहं भो स्वामिन्नियत मनसा त्वां हृदि भजन् भद्रे संसारे यन्वरत दुःखे अतिविरसः। लभेयं तां शान्तिं परं मुनिभिर्याह्यधिगता दयां कृत्वा मे त्वं वितरपरशान्तिं भवहर। विधाता चेद्विश्वं सृजति सृजतां मे शुभकृतिं विदुश्चेत्पातामावतु जनिमृतेर्दुःखजलधे। हरः संहर्ता संहरतु मम शोकं सजनकं यथाहं मुक्तः स्यां किमपि तु तथा ते विदधताम्। अहं ब्रह्मानन्दस्त्वमपि च तदाख्यः सुविदितस्ततोऽहं भिन्नो नो कथमपि भवतः श्रुतिदृशा। तथा चेदानीं त्वं त्वयि मम विभेदस्य जननीं स्वमायां संवार्य प्रभव मम भेदं निरसितुं। कदाहं हे स्वामिञ्ज निमृतिमयं दुःखनिबिडं भवं हित्वा सत्ये अनवरतसुखे स्वात्मवपुषि। रमे तस्मिन् नित्यं निखिलमुनयो ब्रह्मरसिका रमन्ते यस्मिंस्ते कृत सकलकृत्या यतिवरा। पठन्त्येके शास्त्रं निगमपरे तत्परतया यजन्त्यन्ये त्वां वै ददति च पदार्थास्तव हितान्। अहं तु स्वामिस्ते शरणं गमं संसृतिभयाद्यथा ते प्रीतिः स्याद्धितकर तथा त्वं कुरु विभो। अहं ज्योतिर्नित्यो गगनमिव तृप्तः सुखमयः श्रुतौ सिद्धो द्वैतः कथमपि न भिन्नोऽस्मि विद्युतः। इति ज्ञाते तत्त्वे भवति च परः संसृतिलया ततस्तत्त्वज्ञानं मयि सुघटयेस्त्वं हि कृपया। अनादौ संसारे जनिमृति मये दुःखितमना मुमुक्षुः संकश्चिद्भजति हि गुरुं ज्ञानपरमम्। ततो ज्ञात्वा यं वै तुदति न पुनः क्लेशनिवहै भजेऽहं तमदेवं भवति च परो यस्य भजनात्। विवेको वैराग्यो न च शमदमाद्याः षड्परे
मुमुक्षा मे नास्ति प्रभवति कथं ज्ञानममलम्। अतः संसाराब्धेस्तरन् सरणिं मामुपदिशन् स्वबुद्धिं श्रोतीम मे वितर भगवन् सत्त्वं हि कृपया। कदाहं भो स्वामिन् निगममतिवेद्यं शिवमयं चिदानन्दं नित्यं श्रुतिहृतपरिच्छेदनिवहं त्वमर्थाभिन्नं त्वाम्भिरम् इहात्मन्यविरतं मनीषामेवं मे सफलय वदान्य स्वकृपया। यदर्थं सर्वं वै प्रियं सुधनादिप्रभवति स्वयं नान्यार्थो ह्रिप्रिय इति च वेदे प्रविदितम्। स आत्मा सर्वेषां जनिमृतिमतां वेदगदित् तस्ततोऽहं तं वेद्यं सततममलं यामि शरणम्। मया त्यक्तं सर्वं कथमपि भवेत् स्वात्मनि मतिस्त्वदीया माया मां प्रति तु विपरीतं कृतवती। ततो अहं किं कुर्यां न हि मम मतिः क्वापि चरति दयां कृत्वा नाथ स्वपदशरणं देहि शिवदां। नगा दैत्याः कीशा भवजलधिपारं हि गमितास्त्वया चान्ये स्वामिन् किमिति समये अस्मिच्छयितवान्। न हेलां त्वं कुर्यास्त्वयि निहित सर्वे मयि विभो न हि त्वाहं हित्वा कमपि शरणं चान्यमगमम्। अनन्ताद्या विज्ञान गुणजलधेस्ते अनन्तं गमनतः न पारं यायात्तव गुणगणानां कथमयम्। गुणवद्धि त्वां जनिमृतिहरं याति परमां गतिं योगी प्राप्यामिति मनसि बुद्ध्वाहमन्वहम्। इति श्रीपरमेश्वरस्तुतिस्तोत्रं सम्पूर्णम्। अथ श्रीपरमेश्वरस्तुतिस्तोत्रम्। त्वमेकः शुद्धोऽसि त्वयि निगमबाह्यामलमयं प्रपञ्चं पश्यन्ति भ्रमपरवशाः पापनिरताः बहिस्तेभ्यः कृत्वा स्वपदशरणं आनय विभो। गजेन्द्रे दृष्टं ते शरणद वदान्यं स्वपददम् न सृष्टेऽस्ते हानिर्यदि कृपयातोऽवसि च मां। त्वयानेके गुप्ता व्यसनमिति ते अस्ति श्रुतिपथे अतो मामुद्धरतुं घटय मयि दृष्टा सुविमलां न रिक्तां मे याञ्चां स्वजनरतकर्तुं भवहरे। कदाहं भो स्वामिन्नियत मनसा त्वां हृदि भजन् भद्रे संसारे यन्वरत दुःखे अतिविरसः लभेयं तां शान्तिं परं मुनिभिर्याह्यधिगता दयां कृत्वा मे त्वं वितरपरशान्तिं भवहर। विधाता चेद्विश्वं सृजति सृजतां मे शुभकृतिं विदुश्चेत्पातामावतु जनिमृतेर्दुःखजलधे। हरः संहर्ता संहरतु मम शोकं सजनकं यथाहं मुक्तः स्यां किमपि तु तथा ते विदधताम्। अहं ब्रह्मानन्दस्त्वमपि च तदाख्यः सुविदितस्ततोऽहं भिन्नो नो कथमपि भवतः श्रुतिदृशा। तथा चेदानीं त्वं त्वयि मम विभेदस्य जननीं स्वमायां संवार्य प्रभव मम भेदं निरसितुं। कदाहं हे स्वामिञ्ज निमृतिमयं दुःखनिबिडं भवं हित्वा सत्ये अनवरतसुखे स्वात्मवपुषि रमे तस्मिन् नित्यं निखिलमुनयो ब्रह्मरसिका रमन्ते यस्मिंस्ते कृत सकलकृत्या यतिवरा। पठन्त्येके शास्त्रं निगमपरे तत्परतया यजन्त्यन्ये त्वां वै ददति च पदार्थास्तव हितान्। अहं तु स्वामिस्ते शरणं गमं संसृतिभयाद्यथा ते प्रीतिः स्याद्धितकर तथा त्वं कुरु विभो। अहं ज्योतिर्नित्यो गगनमिव तृप्तः सुखमयः श्रुतौ सिद्धो द्वैतः कथमपि न भिन्नोऽस्मि विद्युतः। इति ज्ञाते तत्त्वे भवति च परः संसृतिलया
ततस्तत्त्वज्ञानं मयि सुघटयेस्त्वं हि कृपया। अनादौ संसारे जनिमृति मये दुःखितमना मुमुक्षुः सङ्कश्चिद् भजति हि गुरुं ज्ञानपरमम्। ततो ज्ञात्वायं वै तुदति न पुनः क्लेशनिवहै भजेऽहं तमदेवं भवति च परो यस्य भजनात्। विवेको वैराग्यो न च शमदमाद्याः षड्परे मुमुक्षा मे नास्ति प्रभवति कथं ज्ञानममलम्। अतः संसाराब्धेस्तरन् सरणिं मामुपदिशन् स्वबुद्धिं श्रोतीम मे वितर भगवन् सत्त्वं हि कृपया। कदाहं भो स्वामिन् निगममतिवेद्यं शिवमयं चिदानन्दं नित्यं श्रुतिहृतपरिच्छेदनिवहम् त्वमर्थाभिन्नं त्वाम्भिरम् इहात्मन्यविरतं मनीषामेवं मे सफलय वदान्य स्वकृपया। यदर्थं सर्वं वै प्रियं सुधनादिप्रभवति स्वयं नान्यार्थो ह्रिप्रिय इति च वेदे प्रविदितम्। स आत्मा सर्वेषां जनिमृतिमतां वेदगदित तस्ततोऽहं तं वेद्यं सततममलं यामि शरणम्। मया त्यक्तं सर्वं कथमपि भवेत् स्वात्मनि मतिस्त्वदीया माया मां प्रति तु विपरीतं कृतवती। ततो अहं किं कुर्यां न हि मम मतिः क्वापि चरति दयां कृत्वा नाथ स्वपदशरणं देहि शिवदाम्। नगा दैत्याः कीशा भवजलधिपारं हि गमितास्त्वया चान्ये स्वामिन् किमिति समये अस्मिच्छयितवान्। न हेलां त्वं कुर्यास्त्वयि निहित सर्वे मयि विभो न हि त्वाहं हित्वा कमपि शरणं चान्यमगमम्। अनन्ताद्या विज्ञान गुणजलधेस्ते अनन्तं गमनतः न पारं यायात्तव गुणगणानां कथमयम्। गुणवद्धि त्वामजनिमृतिहरं याति परमां गतिं योगी प्राप्यामिति मनसि बुद्ध्वाहमन्वहम्। इति श्रीपरमेश्वरस्तुतिस्तोत्रं सम्पूर्णम्। अथ श्रीपरमेश्वरस्तुतिस्तोत्रम्। त्वमेकः शुद्धोऽसि त्वयि निगमबाह्यामलमयं प्रपञ्चं पश्यन्ति भ्रमपरवशाः पापनिरताः बहिस्तेभ्यः कृत्वा स्वपदशरणं आनय विभो। गजेन्द्रे दृष्टं ते शरणद वदान्यं स्वपददम्। न सृष्टेऽस्ते हानिर्यदि कृपयातोऽवसि च मां त्वयानेके गुप्ता व्यसन्नमिति ते अस्ति श्रुतिपथे। अतो मामुद्धरतुं घटय मयि दृष्टा सुविमलां न रिक्तां मे याञ्चां स्वजनव्रतकर्तुं भवहरे। कदाहं भो स्वामिन्नियत मनसा त्वां हृदि भजन् भद्रे संसारे यन्वरत दुःखे अतिविरसः लभेयं तां शान्तिं परं मुनिभिर्याह्यधिगता दयां कृत्वा मे त्वं वितरपरशान्तिं भवहर। विधाता चेद्विश्वं सृजति सृजतां मे शुभकृतिं विदुश्चेत्पातामावतु जनिमृतेर्दुःखजलधे। हरः संहर्ता संहरतु मम शोकं सजनकं यथाहं मुक्तः स्यां किमपि तु तथा ते विदधताम्। अहं ब्रह्मानन्दस्त्वमपि च तदाख्यः सुविदितस्ततोऽहं भिन्नो नो कथमपि भवतः श्रुतिदृशा। तथा चेदानीं त्वयि मम विभेदस्य जननीं स्वमायां संवार्य प्रभव मम भेदं निरसितुं। कदाहं हे स्वामिञ्ज निमृतिमयं दुःखनिबिडं भवं हित्वा सत्ये अनवरतसुखे स्वात्मवपुषि। रमे तस्मिन् नित्यं निखिलमुनयो ब्रह्मरसिका रमन्ते यस्मिंस्ते कृत सकलकृत्या यतिवरा। पठन्त्येके शास्त्रं निगमपरे तत्परतया
यजन्त्यन्ये त्वां वै ददति च पदार्थास्तव हितान्। अहं तु स्वामिस्ते शरणं गमं संसृतिभयाद्यथा ते प्रीतिः स्याद्धितकर तथा त्वं कुरु विभो। अहं ज्योतिर्नित्यो गगनमिव तृप्तः सुखमयः श्रुतौ सिद्धोऽद्वैतः कथमपि न भिन्नोऽस्मि विद्युतः। इति ज्ञाते तत्त्वे भवति च परः संसृतिलया ततस्तत्त्वज्ञानं मयि सुघटयेस्त्वं हि कृपया। अनादौ संसारे जनिमृति मये दुःखितमना मुमुक्षुः सङ्कश्चिद् भजति हि गुरुं ज्ञानपरमं। ततो ज्ञात्वायं वै तुदति न पुनः क्लेशनिवहै भजेऽहं तमदेवं भवति च परो यस्य भजनात्। विवेको वैराग्यो न च शमदमाद्याः षड्परे मुमुक्षा मे नास्ति प्रभवति कथं ज्ञानममलम्। अतः संसाराब्धेस्तरन् सरणिं मामुपदिशन् स्वबुद्धिं श्रोतीं मे वितर भगवन् सत्त्वं हि कृपया। कदाहं भो स्वामिन् निगममतिवेद्यं शिवमयं चिदानन्दं नित्यं श्रुतिहृतपरिच्छेदनिवहं त्वमर्थाभिन्नं त्वाम्भिरम् इहात्मन्यविरतं मनीषामेवं मे सफलय वदान्य स्वकृपया। यदर्थं सर्वं वै प्रियं सुधनादिप्रभवति स्वयं नान्यार्थो ह्रिप्रिय इति च वेदे प्रविदितं। स आत्मा सर्वेषां जनिमृतिमतां वेदगदित तस्ततोऽहं तं वेद्यं सततममलं यामि शरणं। मया त्यक्तं सर्वं कथमपि भवेत् स्वात्मनि मतिस्त्वदीया माया मां प्रति तु विपरीतं कृतवती। ततो अहं किं कुर्यां न हि मम मतिः क्वापि चरति दयां कृत्वा नाथ स्वपदशरणं देहि शिवदां। नगा दैत्याः कीशा भवजलधिपारं हि गमितास्त्वया चान्ये स्वामिन् किमिति समये अस्मिच्छयितवान्। न हेलां त्वं कुर्यास्त्वयि निहित सर्वे मयि विभो न हि त्वाहं हित्वा कमपि शरणं चान्यमगमम्। अनन्ताद्या विज्ञान गुणजलधेस्ते अनन्तं गमनतः न पारं यायात्तव गुणगणानां कथमयम्। गुणवद्धि त्वां जनिमृतिहरं याति परमां गतिं योगी प्राप्यामिति मनसि बुद्ध्वाहमन्वहम्। इति श्रीपरमेश्वरस्तुतिस्तोत्रं सम्पूर्णम्। अथ श्रीपरमेश्वरस्तुतिस्तोत्रम्। त्वमेकः शुद्धोऽसि त्वयि निगमबाह्यामलमयं प्रपञ्चं पश्यन्ति भ्रमपरवशाः पापनिरताः बहिस्तेभ्यः कृत्वा स्वपदशरणं आनय विभो। गजेन्द्रे दृष्टं ते शरणद वदान्यं स्वपददं न सृष्टेऽस्ते हानिर्यदि कृपयातोऽवसि च मां। त्वयानेके गुप्ता व्यसनमिति ते अस्ति श्रुतिपथे अतो मामुद्धरतुं घटय मयि दृष्टा सुविमलां न रिक्तां मे याञ्चां स्वजनरतकर्तुं भवहरे। कदाहं भो स्वामिन्नियत मनसा त्वां हृदि भजन् भद्रे संसारे यन्वरत दुःखे अतिविरसः लभेयं तां शान्तिं परं मुनिभिर्याह्यधिगता दयां कृत्वा मे त्वं वितरपरशान्तिं भवहर। विधाता चेद्विश्वं सृजति सृजतां मे शुभकृतिं विदुश्चेत्पातामावतु जनिमृतेर्दुःखजलधे। हरः संहर्ता संहरतु मम शोकं सजनकं यथाहं मुक्तः स्यां किमपि तु तथा ते विदधताम्। अहं ब्रह्मानन्दस्त्वमपि च तदाख्यः सुविदितस्ततोऽहं भिन्नो नो कथमपि भवतः श्रुतिदृशा। तथा चेदानीं त्वं त्वयि मम विभेदस्य जननीं
स्वमायां संवार्य प्रभव मम भेदं निरसितुं। कदाहं हे स्वामिन्ज निमृतिमयं दुःखनिबिडं भवं हित्वा सत्ये अनवरतसुखे स्वात्मवपुषि। रमे तस्मिन् नित्यं निखिलमुनयो ब्रह्मरसिका रमन्ते यस्मिंस्ते कृत सकलकृत्या यतिवरा। पठन्त्येके शास्त्रं निगमपरे तत्परतया यजन्त्यन्ये त्वां वै ददति च पदार्थास्तव हितान्। अहं तु स्वामिस्ते शरणं गमं संसृतिभयाद्यथा ते प्रीतिः स्याद्धितकर तथा त्वं कुरु विभो। अहं ज्योतिर्नित्यो गगनमिव तृप्तः सुखमयः श्रुतो सिद्धोऽद्वैतः कथमपि न भिन्नोऽस्मि विद्युतः। इति ज्ञाते तत्त्वे भवति च परः संसृतिलया ततस्तत्त्वज्ञानं मयि सुघटयेस्त्वं हि कृपया। अनादौ संसारे जनिमृति मये दुःखितमना मुमुक्षुः सङ्कश्चिद् भजति हि गुरुं ज्ञानपरमं। ततो ज्ञात्वा यं वै तुदति न पुनः क्लेशनिवहै भजेऽहं तमदेवं भवति च परो यस्य भजनात्। विवेको वैराग्यो न च शमदमाद्याः षड्परे मुमुक्षा मे नास्ति प्रभवति कथं ज्ञानममलम्। अतः संसाराब्धेस्तरन् सरणिं मामुपदिशन् स्वबुद्धिं श्रोतीं मे वितर भगवन् सत्त्वं हि कृपया। कदाहं भो स्वामिन् निगममतिवेद्यं शिवमयं चिदानन्दं नित्यं श्रुतिहृतपरिच्छेदनिवहं। त्वमर्थाभिन्नं त्वाम्भिरम् इहात्मन्यविरतं मनीषामेवं मे सफलय वदान्य स्वकृपया। यदर्थं सर्वं वै प्रियं सुधनादिप्रभवति स्वयं नान्यार्थो ह्रिप्रिय इति च वेदे प्रविदितं। स आत्मा सर्वेषां जनिमृतिमतां वेदगदितस्ततोऽहं तं वेद्यं सततममलं यामि शरणम्। मया त्यक्तं सर्वं कथमपि भवेत् स्वात्मनि मतिस्त्वदीया माया मां प्रति तु विपरीतं कृतवती। ततो अहं किं कुर्यां न हि मम मतिः क्वापि चरति दयां कृत्वा नाथ स्वपदशरणं देहि शिवदाम्। नगा दैत्याः कीशा भवजलधिपारं हि गमितास्त्वया चान्ये स्वामिन् किमिति समये अस्मिच्छयितवान्। न हेलां त्वं कुर्यास्त्वयि निहित सर्वे मयि विभो न हि त्वाहं हित्वा कमपि शरणं चान्यमगमम्। अनन्ताद्या विज्ञान गुणजलधेस्ते अनन्तं गमनतः न पारं यायात्तव गुणगणानां कथमयम्। गुणवद्धि त्वामजनिमृतिहरं याति परमां गतिं योगी प्राप्यामिति मनसि बुद्ध्वाहमन्वहम्। इति श्रीपरमेश्वरस्तुतिस्तोत्रं सम्पूर्णम्। अथ श्रीपरमेश्वरस्तुतिस्तोत्रम्। त्वमेकः शुद्धोऽसि त्वयि निगमबाह्यामलमयं प्रपञ्चं पश्यन्ति भ्रमपरवशाः पापनिरताः। बहिस्तेभ्यः कृत्वा स्वपदशरणं आनय विभो गजेन्द्रे दृष्टं ते शरणद वदान्यं स्वपददम्। न सृष्टेऽस्ते हानिर्यदि कृपयातोऽवसि च मां त्वयानेके गुप्ता व्यसन्नमिति ते अस्ति श्रुतिपथे। अतो मामुद्धरतुं घटय मयि दृष्टा सुविमलां न रिक्तां मे याञ्चां स्वजनव्रतकर्तुं भवहरे। कदाहं भो स्वामिन्नियत मनसा त्वां हृदि भजन् भद्रे संसारे यन्वरत दुःखे अतिविरसः लभेयं तां शान्तिं परं मुनिभिर्याह्यधिगता दयां कृत्वा मे त्वं वितरपरशान्तिं भवहर। विधाता चेद्विश्वं सृजति सृजतां मे शुभकृतिं
विदुश्चेत्पातामावतु जनिमृतेर्दुःखजलधेः। हरः संहर्ता संहरतु मम शोकं सजनकं। यथाहं मुक्तः स्यां किमपि तु तथा ते विदधताम्। अहं ब्रह्मानन्दस्त्वमपि च तदाख्यः सुविदितस्ततोऽहं भिन्नो नो कथमपि भवतः श्रुतिदृशा। तथा चेदानीं त्वं त्वयि मम विभेदस्य जननीं स्वमायां संवार्य प्रभव मम भेदं निरसितुं। कदाहं हे स्वामिन्ज निमृतिमयं दुःखनिबिडं भवं हित्वा सत्ये अनवरतसुखे स्वात्मवपुषि। रमे तस्मिन् नित्यं निखिलमुनयो ब्रह्मरसिका रमन्ते यस्मिंस्ते कृत सकलकृत्या यतिवरा। पठन्त्येके शास्त्रं निगमपरे तत्परतया यजन्त्यन्ये त्वां वै ददति च पदार्थास्तव हितान्। अहं तु स्वामिस्ते शरणं गमं संसृतिभयाद्यथा ते प्रीतिः स्याद्धितकर तथा त्वं कुरु विभो। अहं ज्योतिर्नित्यो गगनमिव तृप्तः सुखमयः श्रुतौ सिद्धोऽद्वैतः कथमपि न भिन्नोऽस्मि विद्युतः। इति ज्ञाते तत्त्वे भवति च परः संसृतिलया ततस्तत्त्वज्ञानं मयि सुघटयेस्त्वं हि कृपया। अनादौ संसारे जनिमृति मये दुःखितमना मुमुक्षुः संकश्चिद्भजति हि गुरुं ज्ञानपरमं। ततो ज्ञात्वायं वै तुदति न पुनः क्लेशनिवहै भजेऽहं तमदेवं भवति च परो यस्य भजनात्। विवेको वैराग्यो न च शमदमाद्याः षड्परे मुमुक्षा मे नास्ति प्रभवति कथं ज्ञानममलम्। अतः संसाराब्धेस्तरन् सरणिं मामुपदिशन् स्वबुद्धिं श्रोतीं मे वितर भगवन् सत्त्वं हि कृपया। कदाहं भो स्वामिन् निगममतिवेद्यं शिवमयं चिदानन्दं नित्यं श्रुतिहृतपरिच्छेदनिवहं। त्वमर्थाभिन्नं त्वाम्भिरम् इहात्मन्यविरतं मनीषामेवं मे सफलय वदान्य स्वकृपया। यदर्थं सर्वं वै प्रियं सुधनादिप्रभवति स्वयं नान्यार्थो ह्रिप्रिय इति च वेदे प्रविदितम्। स आत्मा सर्वेषां जनिमृतिमतां वेदगदितस्ततोऽहं तं वेद्यं सततममलं यामि शरणं। मया त्यक्तं सर्वं कथमपि भवेत् स्वात्मनि मतिस्त्वदीया माया मां प्रति तु विपरीतं कृतवती। ततो अहं किं कुर्यां न हि मम मतिः क्वापि चरति दयां कृत्वा नाथ स्वपदशरणं देहि शिवदां। नगा दैत्याः कीशा भवजलधिपारं हि गमितास्त्वया चान्ये स्वामिन् किमिति समये अस्मिच्छयितवान्। न हेलां त्वं कुर्यास्त्वयि निहित सर्वे मयि विभो न हि त्वाहं हित्वा कमपि शरणं चान्यमगमम्। अनन्ताद्या विज्ञानगुणजलधेस्ते अनन्तं गमनतः न पारं यायात्तव गुणगणानां कथमयम्। गुणवद्धि त्वामजनिमृतिहरं याति परमां गतिं योगी प्राप्यामिति मनसि बुद्ध्वाहमन्वहम्। इति श्रीपरमेश्वरस्तुतिस्तोत्रं सम्पूर्णम्। अथ श्रीपरमेश्वरस्तुतिस्तोत्रम्। त्वमेकः शुद्धोऽसि त्वयि निगमबाह्यामलमयं प्रपञ्चं पश्यन्ति भ्रमपरवशाः पापनिरताः। बहिस्तेभ्यः कृत्वा स्वपदशरणं आनय विभो गजेन्द्रे दृष्टं ते शरणद वदान्यं स्वपददं। न सृष्टेऽस्ते हानिर्यदि कृपयातोऽवसि च मां त्वयानेके गुप्ता व्यसनमिति ते अस्ति श्रुतिपथे। अतो मामुद्धरतुं घटय मयि दृष्टा सुविमलां
न रिक्तां मे याञ्चां स्वजनव्रतकर्तुं भवहरे। कदाहं भो स्वामिन्नियत मनसा त्वां हृदि भजन् भद्रे संसारे यन्वरत दुःखे अतिविरसः। लभेयं तां शान्तिं परं मुनिभिर्यधिगता दयां कृत्वा मे त्वं वितरपरशान्तिं भवहर। विधाता चेद्विश्वं सृजति सृजतां मे शुभकृतिं विदुश्चेत्पातामावतु जनिमृतेर्दुःखजलधे। हरः संहर्ता संहरतु मम शोकं सजनकं यथाहं मुक्तः स्यां किमपि तु तथा ते विदधताम्। अहं ब्रह्मानन्दस्त्वमपि च तदाख्यः सुविदितस्ततोऽहं भिन्नो नो कथमपि भवतः श्रुतिदृशा। तथा चेदानीं त्वं त्वयि मम विभेदस्य जननीं स्वमायां संवार्य प्रभव मम भेदं निरसितुं। कदाहं हे स्वामिन्ज निमृतिमयं दुःखनिबिडं भवं हित्वा सत्ये अनवरतसुखे स्वात्मवपुषि। रमे तस्मिन् नित्यं निखिलमुनयो ब्रह्मरसिका रमन्ते यस्मिंस्ते कृत सकलकृत्या यतिवरा। पठन्त्येके शास्त्रं निगमपरे तत्परतया यजन्त्यन्ये त्वां वै ददति च पदार्थास्तव हितान्। अहं तु स्वामिस्ते शरणं गमं संसृतिभयाद्यथा ते प्रीतिः स्याद्धितकर तथा त्वं कुरु विभो। अहं ज्योतिर्नित्यो गगनमिव तृप्तः सुखमयः श्रुतौ सिद्धोऽद्वैतः कथमपि न भिन्नोऽस्मि विद्युतः। इति ज्ञाते तत्त्वे भवति च परः संसृतिलया ततस्तत्त्वज्ञानं मयि सुघटयेस्त्वं हि कृपया। अनादौ संसारे जनिमृति मये दुःखितमना मुमुक्षुः संकश्चिद्भजति हि गुरुं ज्ञानपरमं। ततो ज्ञात्वायं वै तुदति न पुनः क्लेशनिवहै भजेऽहं तमदेवं भवति च परो यस्य भजनात्। विवेको वैराग्यो न च शमदमाद्याः षड्परे मुमुक्षा मे नास्ति प्रभवति कथं ज्ञानममलम्। अतः संसाराब्धेस्तरन् सरणिं मामुपदिशन् स्वबुद्धिं श्रोतीं मे वितर भगवन् सत्त्वं हि कृपया। कदाहं भो स्वामिन् निगममतिवेद्यं शिवमयं चिदानन्दं नित्यं श्रुतिहृतपरिच्छेदनिवहं त्वमर्थाभिन्नं त्वाम्भिरम् इहात्मन्यविरतं मनीषामेवं मे सफलय वदान्य स्वकृपया। यदर्थं सर्वं वै प्रियं सुधनादिप्रभवति स्वयं नान्यार्थो ह्रिप्रिय इति च वेदे प्रविदितं। स आत्मा सर्वेषां जनिमृतिमतां वेदगदितस्ततोऽहं तं वेद्यं सततममलं यामि शरणम्। मया त्यक्तं सर्वं कथमपि भवेत् स्वात्मनि मतिस्त्वदीया माया मां प्रति तु विपरीतं कृतवती। ततो अहं किं कुर्यां न हि मम मतिः क्वापि चरति दयां कृत्वा नाथ स्वपदशरणं देहि शिवदां। नगा दैत्याः कीशा भवजलधिपारं हि गमितास्त्वया चान्ये स्वामिन् किमिति समये अस्मिच्छयितवान्। न हेलां त्वं कुर्यास्त्वयि निहित सर्वे मयि विभो न हि त्वाहं हित्वा कमपि शरणं चान्यमगमम्। अनन्ताद्या विज्ञान गुणजलधेस्ते अनन्तं गमनतः न पारं यायात्तव गुणगणानां कथमयम्। गुणवद्धि त्वामजनिमृतिहरं याति परमां गतिं योगी प्राप्यामिति मनसि बुद्ध्वाहमन्वहम्। इति श्रीपरमेश्वरस्तुतिस्तोत्रं सम्पूर्णम्। अथ श्रीपरमेश्वरस्तुतिस्तोत्रम्। त्वमेकः शुद्धोऽसि त्वयि निगमबाह्यामलमयं
प्रपञ्चं पश्यन्ति भ्रमपरवशाः पापनिरताः बहिस्तेभ्यः कृत्वा स्वपदशरणं मानय विभो गजेन्द्रे दृष्टं ते शरणद वदान्यं स्वपददम् न सृष्टेऽस्ते हानिर्यदि कृपयातोऽवसि च मां त्वयानेके गुप्ता व्यसन्नमिति ते अस्ति श्रुतिपथे अतो मामुद्धरतुं घटय मयि दृष्टा सुविमलां न रिक्तां मे याञ्चां स्वजनव्रतकर्तुं भवहरे कदाहं भो स्वामिन्नियत मनसा त्वां हृदि भजन् भद्रे संसारे यन्वरत दुःखे अतिविरसः लभेयं तां शान्तिं परं मुनिभिर्याह्यधिगता दयां कृत्वा मे त्वं वितरपरशान्तिं भवहर विधाता चेद्विश्वं सृजति सृजतां मे शुभकृतिं विदुश्चेत्पातामावतु जनिमृतेर्दुःखजलधे हरः संहर्ता संहरतु मम शोकं सजनकं यथाहं मुक्तः स्यां किमपि तु तथा ते विदधताम् अहं ब्रह्मानन्दस्त्वमपि च तदाख्यः सुविदितस्ततोऽहं भिन्नो नो कथमपि भवतः श्रुतिदृशा तथा चेदानीं त्वं त्वयि मम विभेदस्य जननीं स्वमायां संवार्य प्रभव मम भेदं निरसितुं कदाहं हे स्वामिञ्ज निमृतिमयं दुःखनिबिडं भवं हित्वा सत्ये अनवरतसुखे स्वात्मवपुषि रमे तस्मिन् नित्यं निखिलमुनयो ब्रह्मरसिका रमन्ते यस्मिंस्ते कृत सकलकृत्या यतिवरा पठन्त्येके शास्त्रं निगमपरे तत्परतया यजन्त्यन्ये त्वां वै ददति च पदार्थास्तव हितान् अहं तु स्वामिस्ते शरणं गमं संसृतिभयाद्यथा ते प्रीतिः स्याद्धितकर तथा त्वं कुरु विभो अहं ज्योतिर्नित्यो गगनमिव तृप्तः सुखमयः श्रुतौ सिद्धो द्वैतः कथमपि न भिन्नोऽस्मि विद्युतः इति ज्ञाते तत्त्वे भवति च परः संसृतिलया ततस्तत्त्वज्ञानं मयि सुघटयेस्त्वं हि कृपया अनादौ संसारे जनिमृति मये दुःखितमना मुमुक्षुः संकश्चिद् भजति हि गुरुं ज्ञानपरमं ततो ज्ञात्वा यं वै तुदति न पुनः क्लेशनिवहै भजेऽहं तमदेवं भवति च परो यस्य भजनात् विवेको वैराग्यो न च शमदमाद्याः षड्परे मुमुक्षा मे नास्ति प्रभवति कथं ज्ञानममलम् अतः संसाराब्धेस्तरन् सरणिं मामुपदिशन् स्वबुद्धिं श्रोतीं मे वितर भगवन् सत्त्वं हि कृपया कदाहं भो स्वामिन् निगममतिवेद्यं शिवमयं चिदानन्दं नित्यं श्रुतिहृतपरिच्छेदनिवहं त्वमर्थाभिन्नं त्वाम्भिरम् इहात्मन्यविरतं मनीषामेवं मे सफलय वदान्य स्वकृपया यदर्थं सर्वं वै प्रियं सुधनादिप्रभवति स्वयं नान्यार्थो ह्रिप्रिय इति च वेदे प्रविदितम् स आत्मा सर्वेषां जनिमृतिमतां वेदगदित तस्ततोऽहं तं वेद्यं सततममलं यामि शरणं मया त्यक्तं सर्वं कथमपि भवेत् स्वात्मनिमतिस्त्वदीया माया मां प्रति तु विपरीतं कृतवती ततो अहं किं कुर्यां न हि मम मतिः क्वापि चरति दयां कृत्वा नाथ स्वपदशरणं देहि शिवदां नगा दैत्याः कीशा भवजलधिपारं हि गमितास्त्वया चान्ये स्वामिन् किमिति समये अस्मिच्छयितवान् न हेलां त्वं कुर्यास्त्वयि निहित सर्वे मयि विभो न हि त्वाहं हित्वा कमपि शरणं चान्यमगमम् अनन्ताद्या विज्ञान गुणजलधेस्ते अनन्तं गमनतः
न पारं यायात्तव गुणगणानां कथमयं गुणवद्धि त्वामजनिमृतिहरं याति परमां गतिं योगी प्राप्यामिति मनसि बुद्ध्वाहमन्वहम् इति श्रीपरमेश्वरस्तुतिस्तोत्रं सम्पूर्णम्। अथ श्रीपरमेश्वरस्तुतिस्तोत्रम्। त्वमेकः शुद्धोऽसि त्वयि निगमबाह्यामलमयं प्रपञ्चं पश्यन्ति भ्रमपरवशाः पापनिरताः बहिस्तेभ्यः कृत्वा स्वपदशरणम् आनय विभो गजेन्द्रे दृष्टं ते शरणद वदान्यं स्वपददम् न सृष्टेऽस्ते हानिर्यदि कृपयातोऽवसि च मां त्वयानेके गुप्ता व्यसन्नमिति ते अस्ति श्रुतिपथे अतो मामुद्धरतुं घटय मयि दृष्टा सुविमलां न रिक्तां मे याञ्चां स्वजनरतकर्तुं भवहरे कदाहं भो स्वामिन्नियत मनसा त्वां हृदि भजन् भद्रे संसारे यन्वरत दुःखे अतिविरसः लभेयं तां शान्तिं परं मुनिभिर्याह्यधिगता दयां कृत्वा मे त्वं वितरपरशान्तिं भवहर विधाता चेद्विश्वं सृजति सृजतां मे शुभकृतिं विदुश्चेत्पातामावतु जनिमृतेर्दुःखजलधे हरः संहर्ता संहरतु मम शोकं सजनकं यथाहं मुक्तः स्यां किमपि तु तथा ते विदधताम् अहं ब्रह्मानन्दस्त्वमपि च तदाख्यः सुविदितस्ततोऽहं भिन्नो नो कथमपि भवतः श्रुतिदृशा तथा चेदानीं त्वं त्वयि मम विभेदस्य जननीं स्वमायां संवार्य प्रभव मम भेदं निरसितुं कदाहं हे स्वामिञ्ज निमृतिमयं दुःखनिबिडं भवं हित्वा सत्ये अनवरतसुखे स्वात्मवपुषि रमे तस्मिन् नित्यं निखिलमुनयो ब्रह्मरसिका रमन्ते यस्मिंस्ते कृत सकलकृत्या यतिवरा पठन्त्येके शास्त्रं निगमपरे तत्परतया यजन्त्यन्ये त्वां वै ददति च पदार्थास्तव हितान् अहं तु स्वामिस्ते शरणं गमं संसृतिभयाद्यथा ते प्रीतिः स्याद्धितकर तथा त्वं कुरु विभो अहं ज्योतिर्नित्यो गगनमिव तृप्तः सुखमयः श्रुतौ सिद्धो द्वैतः कथमपि न भिन्नोऽस्मि विद्युतः इति ज्ञाते तत्त्वे भवति च परः संसृतिलया ततस्तत्त्वज्ञानं मयि सुघटयेस्त्वं हि कृपया अनादौ संसारे जनिमृति मये दुःखितमना मुमुक्षुः संकश्चिद् भजति हि गुरुं ज्ञानपरमं ततो ज्ञात्वा यं वै तुदति न पुनः क्लेशनिवहै भजेऽहं तमदेवं भवति च परो यस्य भजनात् विवेको वैराग्यो न च शमदमाद्याः षड्परे मुमुक्षा मे नास्ति प्रभवति कथं ज्ञानममलम् अतः संसाराब्धेस्तरन् सरणिं मामुपदिशन् स्वबुद्धिं श्रोतीं मे वितर भगवन् सत्वं हि कृपया कदाहं भो स्वामिन् निगममतिवेद्यं शिवमयं चिदानन्दं नित्यं श्रुतिर्हितपरिच्छेदनिवहं त्वमर्थाभिन्नं त्वाम्भिरम् इहात्मन्यविरतं मनीषामेवं मे सफलय वदान्य स्वकृपया यदर्थं सर्वं वै प्रियं सुधनादिप्रभवति स्वयं नान्यार्थो ह्रिप्रिय इति च वेदे प्रविदितं स आत्मा सर्वेषां जनिमृतिमतां वेदगदित तस्ततोऽहं तं वेद्यं सततममलं यामि शरणं मया त्यक्तं सर्वं कथमपि भवेत् स्वात्मनि मतिस्त्वदीया माया मां प्रति तु विपरीतं कृतवती ततो अहं किं कुर्यां न हि मम मतिः क्वापि चरति
दयां कृत्वा नाथ स्वपदशरणं देहि शिवदां। नगादैत्याः कीशा भवजलधिपारं हि गमितास्त्वया। चान्ये स्वामिन् किमिति समये अस्मिच्छयितवान्। न हेलां त्वं कुर्यास्त्वयि निहित सर्वे मयि विभो। न हि त्वाहं हित्वा कमपि शरणं चान्यमगमम्। अनन्ताद्या विज्ञानगुणजलधेस्ते अनन्तं गमनतः। न पारं यायात्तव गुणगणानां कथमयम्। गुणवद्धि त्वामजनिमृतिहरं याति परमां गतिं योगी प्राप्यामिति मनसि बुद्ध्वाहमन्वहम्। इति श्रीपरमेश्वरस्तुतिस्तोत्रं सम्पूर्णम्।